नमो नमः। शुभपराह्नं सर्वेभ्यः भ्रातृभ्यः भगिनीभ्यश्च। अधुना प्राणानन्दः श्रीमद्भगवद्गीतायाः पञ्चमाध्यायस्य षोडशश्लोकं यथामति यथाशक्ति व्याख्यातुं यतते। श्लोकस्तु ज्ञानेन तु तद्ज्ञानं येषां नाशितमात्मनः ते समादित्यवद्ज्ञानं प्रकाशयति तत्परम्। पुनः ज्ञानेन तु तद्ज्ञानं येषां नाशितमात्मनः तेषाम् आदित्यवद्ज्ञानं प्रकाशयति तत्परम्। अर्थात् येषाम् अज्ञानं येषां मनुष्याणाम् अज्ञानं ज्ञानेन एव नाशितं भवति। यदा ज्ञानस्य समुदयः भवति तदा अज्ञानं दूरं गच्छति। यथा प्रातः समये सूर्यस्य प्रकाशेन अन्धकारः दूरं गच्छति, तथा एव ज्ञानस्य प्रकाशेन किं भवति? अज्ञानं दूरं गच्छति। तेषाम् आदित्यवत् ज्ञानं प्रकाशयति तत्परं। यथा सूर्यस्य किरणाः जगत् प्रकाशयति, जगति स्थितानि सर्वाणि वस्तूनि एव दर्शापयति, तथैव यदा ज्ञानम् एव समुदयति मनुष्याणां मनसि तत् ज्ञानमेव आदित्यवत् भास्वरम् अस्ति। सूर्यस्य किरणाः एव उज्ज्वलाः सन्ति, तत् ज्ञानम् अस्माकं मनसि अस्माकं हृदये परमात्मनः दर्शनं कारयति, परमात्मनः अनुभवं कारयति। यथार्थज्ञानेन पुरुषोत्तमस्य अनुभवः भवति, दर्शनं भवति, दिव्यदर्शनं भवति इति भावः। अत्र सूर्यः एकं लौकिकम् उदाहरणं। यथा सूर्यः एव अन्धकारं नाशयति, तथैव ज्ञानम् एव ईश्वरस्य ज्ञानमेव अन्धकारं विनाशयित्वा परमतत्त्वस्य दर्शनं कारयति। सूर्यः अन्धकारं नाशयति, सूर्यः द्रव्याणि दर्शापयति, जगति व्यवहारः दैनिकः व्यवहारः एव सूर्यस्य प्रकाशेन भवति इति सत्यम्। तथैव ज्ञानस्य समुदयेन मनसि ईश्वरं प्राप्तुम् ईश्वरस्य स्वरूपं ज्ञातुं
ईश्वरस्य दिव्यदर्शनं प्राप्तुं मार्गाः अनुक्ताः भवन्ति। योगिनः एव एतादृशः भगवतः आशिषः प्राप्तं जनः एव ईश्वरस्य दिव्यदर्शनं कुर्वन्ति, ईश्वरस्य अनुभवं कुर्वन्ति। एवं केवलं ज्ञानेन भवति। अस्मिन् श्लोके ज्ञानस्य प्रशंसा क्रियते। ज्ञानेन तु तत् ज्ञानं येषां नाशितमात्मनः, येषां जनानाम् अज्ञानं नाशितं तेषां जनानां कृते दिव्यदर्शनस्य सौभाग्यं, देवदर्शनस्य सौभाग्यं, विष्णोः दर्शनस्य सौभाग्यं, वसुदेवस्य दर्शनस्य सौभाग्यम्, आत्मनः परमात्मनः पुरुषोत्तमस्य दर्शनस्य सौभाग्यम् एव सम्भवति। नमो नमः।